Namaste. Welcome back to the session of How to Chant Soundarya Lahari. In this session, we will look into slokams 9 to 12. We will follow the same pattern for learning similar to previous sessions. Shri Matraye Namaha. Slokam 9. महीं मूलाधारे महीं मूलाधारे कमपि मणिपूरे हुतवहं कमपि मणिपूरे हुतवहं स्थितं स्वादिष्टाने स्थितं स्वादिष्टाने हृदि मरुतमाकाशमुपरि हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपतं सकलमपि भित्त्वा कुलपतं सहस्रारे पद्मे सहरहसि पत्या विहरसे सहरहसि पत्या विहरसे. Now, one full line twice. महीं मूलाधारे कमपि मणिपूरे हुतवहं महीं मूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वादिष्टाने हृदि मरुतमाकाशमुपरि स्थितं स्वादिष्टाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपतं मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपतं सहस्रारे पद्मे सहरहसि पत्या विहरसे सहस्रारे पद्मे सहरहसि पत्या विहरसे. Now the full slokam twice. महीं मूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वादिष्टाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपतं सहस्रारे पद्मे सहरहसि पत्या विहरसे. महीं मूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वादिष्टाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपतं सहस्रारे पद्मे सहरहसि पत्या विहरसे. श्लोकं 10. सुधाधारासारैः सुधाधारासारैः चरणयुगलन्तर्विगलितैः चरणयुगलन्तर्विगलितैः प्रपञ्चं सिञ्चन्ति प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः पुनरपि रसाम्नाय महसः. अवाप्य स्वां भूमिम् अवाप्य स्वां भूमिं भुजगनिभम् अद्युष्टवलयं भुजगनिभम् अद्युष्टवलयं स्व आत्मानं कृत्वा स्व आत्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी स्वपिशिकुलकुण्डे कुहरिणी सुधाधारासारैः चरणयुगलन्तर्विगलितैः सुधाधारासारैः चरणयुगलन्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नायमहसः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नायमहसः अवाप्य स्वां भूमिं भुजगनिभम् अद्युष्टवलयम् अवाप्य स्वां भूमिं भुजगनिभम् अद्युष्टवलयं स्व आत्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी स्व आत्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी सुधाधारासारैः चरणयुगलन्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नायमहसः अवाप्य स्वां भूमिं भुजगनिभम् अद्युष्टवलयं स्व आत्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी सुधाधारासारैः चरणयुगलन्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नायमहसः अवाप्य स्वां भूमिं भुजगनिभम् अद्युष्टवलयं स्व आत्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी. सुधाधारासारैः चरणयुगलन्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नायमहसः अवाप्य स्वां भूमिं भुजगनिभम् अद्युष्टवलयं स्व आत्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी. श्लोकं 11. चतुर्भिः श्रीकण्ठैः चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः प्रभिन्नाभिः शम्भोः नवभिरपि मूलप्रकृतिभिः नवभिरपि मूलप्रकृतिभिः 44 44 वसुदलकलाश्रत्रिवलया वसुदलकलाश्रत्रिवलया त्रिरेकाभिशार्दं तिरेकाभिशार्दं। तव शरणकोणाः परिणताः। तव शरणकोणाः परिणताः। चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि। चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि। प्रभिन्नाभिः सम्भोः नवभिरपि मूलप्रकृतिभिः। प्रभिन्नाभिः सम्भोः नवभिरपि मूलप्रकृतिभिः। 44 वसुदलकलाश्रत्रिवलया। 44 वसुदलकलाश्रत्रिवलया। त्रिरेकाभिशार्दं तव शरणकोणाः परिणताः। त्रिरेकाभिशार्दं तव शरणकोणाः परिणताः। चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि। प्रभिन्नाभिः सम्भोः नवभिरपि मूलप्रकृतिभिः। 44 वसुदलकलाश्रत्रिवलया। त्रिरेकाभिशार्दं तव शरणकोणाः परिणताः। चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि। प्रभिन्नाभिः सम्भोः नवभिरपि मूलप्रकृतिभिः। 44 वसुदलकलाश्रत्रिवलया। त्रिरेकाभिशार्दं तव शरणकोणाः परिणताः। Slokam 12. त्वदीयं सौन्दर्यं। त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं। तुहिनगिरिकन्ये तुलयितुं। कवीन्द्रा कल्पन्ते। कवीन्द्रा कल्पन्ते कथमपि विरिञ्चि प्रभृतयः। कथमपि विरिञ्चि प्रभृतयः। यदा लुक्कौत्सुक्यात्। यदा लुक्कौत्सुक्यात् अमरललना यान्ति मनसा। अमरललना यान्ति मनसा। तपोभिर्दुष्प्रापमपि। तपोभिर्दुष्प्रापामपि गिरिशसायुज्यपदवीं। गिरिशसायुज्यपदवीं। त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं। त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं। कवीन्द्रा कल्पन्ते कथमपि विरिञ्चि प्रभृतयः। कवीन्द्रा कल्पन्ते कथमपि विरिञ्चि प्रभृतयः। यदालूकौसुक्यात्। अमरललना यान्ति मनसा यदा लुक्कौत्सुक्यात् अमरललना यान्ति मनसा तपोभिर्दुष्प्रापामपि गिरिशसायुज्यपदवीं तपोभिर्दुष्प्रापामपि गिरिशसायुज्यपदवीं त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्रा कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लुक्कौसुक्यात् अमरललना यान्ति मनसा तपोभिर्दुष्प्रापामपि गिरिशसायुज्यपदवीं त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्रा कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लूकौसुक्यात् अमरललना यान्ति मनसा तपोभिर्दुष्प्रापामपि गिरिशसायुज्यपदवीं. Thank you. Shri Matre Namaha.